श्रीगुरुभ्यो नमः। प्रदोषस्तोत्रम्। जय देव जगन्नाथ जय शङ्कर सरस्वता जय सर्वसुराध्यक्ष जय सर्वसुरार्चिता जय सर्वगुणातीत जय सर्ववरप्रदा जय नित्यनिराधार जय विश्वम्भराव्यया जय विश्वैकवन्द्येश जय नागेन्द्रभूषणा जय गौरीपते शम्भो जय चन्द्रार्धशेखरा जय कोट्यर्कसङ्कास जयानन्तगुणाश्रया जय भद्रविरूपाक्ष जयाचिन्त्यनिरञ्जना जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जना जय दुस्तरसंसारसागरोत्तारणप्रभो प्रसीद मे महादेव संसारार्तस्य खिद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वरः महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहैः प्रपीड्यमानस्य प्रसीद मम शङ्कर दरिद्रः प्रार्थयेद्देवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाधराजा वा प्रार्थयेद्देवमीश्वरम् दीर्घमायुः सदारोग्यम् कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादावत्त शङ्कर शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजाः नश्यन्तु दस्यवो राष्ट्रे जनाः सन्तु निरापदः दुर्भिक्षमारिसन्तापाः शमं यान्तु महीतले सर्वसस्यसमृद्धिश्च भूयात् सुखमया दिशः एवमाराधयेद्देवं पूजान्ते गिरिजापतिम् ब्राह्मणाद् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत् सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा इति श्रीप्रदोषस्तोत्रम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि।